अथ 670तमः सर्गः। तमेवम् शोकसन्तप्तम् भरतम् कैकयीसुतम् उवाच वदताम् श्रेष्ठो वसिष्ठः श्रेष्ठवागृषिः अलम् शोकेन भद्रन्ते राजपुत्रमहायशः प्राप्तकालम् नरपतेः कुरु संयानमुत्तमम् वसिष्ठस्य वचः श्रुत्वा भरतो धरणीम् गतः प्रेतकृत्यानि सर्वाणि कारयामास धर्मवित् उद्धृत्य तैलसंसेकात् स तु भूमौ निवेशितम् आपीतवर्णवदनम् प्रसुप्तमिव भूमिपम् संवेश्य शयने चाग्र्ये नानारत्नपरिष्कृते ततो दशरथम् पुत्रो विललापसुदुःखितः किम् ते व्यवसितम् राजन् प्रोषिते मय्यनागते विवास्य रामम् धर्मज्ञम् लक्ष्मणम् च महाबलम् क्व यास्यसि महाराज हित्वेमम् दुःखितम् जनम् हीनम् पुरुषसिंहेन रामेणाक्लिष्टकर्मणा योगक्षेमम् तु ते व्यग्रम् कोऽस्मिन् कल्पयिता पुरे त्वयि प्रयाते स्वस्तात रामे च वनमाश्रिते विधवा पृथिवीराजम् स्त्वया हीना न राजते हीनचन्द्रेव रजनी नगरी प्रतिभाति माम् एवम् विलपमानम् तम् भरतम् दीनमानसम् अब्रवीद्वचनम् भूयो वसिष्ठस्तु महामुनिः प्रेतकार्याणि यान्यस्य कर्तव्यानि विशाम्पतेः तान्यव्यग्रम् महाबाहो क्रियतामविचारितम् तथेति भरतो वाक्यम् वसिष्ठस्याभिपूज्य तत् ऋत्विक्पुरोहिताचार्याम् स्त्वरयामास सर्वशः ये त्वग्नयो नरेन्द्रस्य अग्न्यगाराद् बहिष्कृताः ऋत्विग्भिर्याजकैश्चैव ते हूयन्ते यथाविधि शिबिकायामथारोप्य राजानम् गतचेतनम् बाष्पकण्ठा विमनसस्तमोचुः परिचारकाः हिरण्यम् च सुवर्णम् च वासांसि विविधानि च प्रकिरन्तो जनामार्गे नृपतेरग्रतो ययुः चन्दनागुरुनिर्यासान् सरलम् पद्मकम् तथा देवदारूणि चाहृत्य क्षेपयन्ति तथा परे गन्धानुच्चावचांश्चान्यांस्तत्र गत्वाथ भूमिपम् तत्र संवेशयामासुश्चिता मध्ये तमृद्विजः तदाहुताशनम् भूत्वा जेपुस्तस्य तदृत्विजः जगुश्च ते यथा शास्त्रम् तत्र सामानि सामगाः शिबिकाभिश्च यानैश्च यथार्हम् तस्य योषितः नगरान्निर्ययुस्तत्र वृद्धैः परिवृतास्तथा प्रसव्यम् चापि तम् चक्रुर्ऋत्विजोऽग्निचितम् नृपम् स्त्रियश्च शोकसन्तप्ताः कौसल्या प्रमुखास्तदा क्रौञ्चीनामिव नारीणाम् निनादस्तत्र शुश्रुवे आर्तानाम् करुणम् काले क्रोशन्तीनाम् सहस्रशः ततो रुदन्त्यो विवशा विलप्य च पुनः पुनः यानेभ्यः सरयूतीरमवतेरुर्नृपाङ्गनाः कृत्वोदकम् ते भरतेन सार्धम् नृपाङ्गना मन्त्रिपुरोहिताश्च पुरम् प्रविश्याश्रुपरीतनेत्रा भूमौ दशाहम् व्यनयन्त दुःखम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 670तमः सर्गः।